व्याहरन्ति त्रयः शिखाः तस्मै तारात्मने मेधा दक्षिणामूर्तये नमः नत्वायं मुनयः सर्वे परं याति दुरासदं नकाररूपिणे मेधा दक्षिणामूर्तये नमः मोहजाल विनुर्मुक्तो ब्रह्म विद्यातीयत्पदं मोकाररूपिणे मेधा दक्षिणामूर्तये नमः भवमाश्रित्ययं विद्वान् न भवो ह्य भवत्परः भकाररूपिणे मेधा दक्षिणामूर्तये नमः गगनाकारबद्भान्ता मनुभाचाखिलं जगत् गकाररूपिणे मेधा दक्षिणामूर्तये नमः वटमूलनिवासायो लोकानां प्रभुरव्ययः वकाररूपिणे मेधा दक्षिणामूर्तये नमः तेजो भिर्यस्य सूर्यो सौकालकृप्तिकरो भवेत् ते काररूपिणे मेधा दक्षिणामूर्तये नमः दक्षत्रिपुरसंहारे यः कालविषभञ्जने दकाररूपिणे मेधा दक्षिणामूर्तये नमः क्षिप्रं भवति वाक्सिद्ध्यर्यन्नामस्मरणानृणां क्षिकाररूपिणे मेधा दक्षिणामूर्तये नमः नाकारवाच्यो यः सुप्तं सन्दीपयति मे मनः नाकाररूपिणे मेधा दक्षिणामूर्तये नमः मूर्तयो ह्यस्तधायस्य जगज्जन्मादिकारणम् मूकाररूपिणे मेधा दक्षिणामूर्तये नमः तत्त्वं ब्रह्मासि परममिति यद्गुरो बोधितः सरे पतात्मने मेधा दक्षिणामूर्तये नमः एमं विदित्वा ब्रह्माद्यादृशयो यान्ति निवृतिं एकाररूपिणे मेधा दक्षिणामूर्तये नमः महतां देवमिच्छाकुर्निगमागमशिवोऽहं मकाररूपिणे मेधा दक्षिणामूर्तये नमः महतां देवमिच्छाकुर्निगमागमयो शिवः मकाररूपिणे मेधा दक्षिणामूर्तये नमः सर्वस्य जगतो ह्यन्तर्बहिर्यो व्याप्य संस्थितः यकाररूपिणे मेधा दक्षिणामूर्तये नमः त्वमेव जगत्साक्षी सृष्टिस्थित्यन्तकारणम् मेकाररूपिणे मेधा दक्षिणामूर्तये नमः धामेति दातृसृष्टेर्यत्कारणं कार्यमुच्यते धाङ्काररूपिणे मेधा दक्षिणामूर्तये नमः
प्रकृतेर्यत् परं जात्वा तादात्म्यं याति वै मुनिः प्राकाररूपिणे मेधा दक्षिणामूर्तये नमः ज्ञानिनोऽयमुपाश्यन्ति तत्त्वातीतं चिदात्मकम् ण्यकाररूपिणे मेधा दक्षिणामूर्तये नमः प्रज्ञा सञ्जायते यस्य जाननामार्चनादिभिः प्रकाररूपिणे मेधा दक्षिणामूर्तये नमः यस्य स्मरणमात्रेण नरो मुक्तसम्बन्धनात् यकाररूपिणे मेधा दक्षिणामूर्तये नमः चेवेर्यन्नेन्द्रियाण्या पुर्विषयेष्विह जाड्यतम् चकाररूपिणे मेधा दक्षिणामूर्तये नमः चवर्यन्नेन्द्रियाण्या उर्विषयेष्वहि जाड्यतां चकाररूपिणे मेधा दक्षिणामूर्तये नमः स्वान्ते विदां जडानां यो दूरे तिष्ठति चिन्मयः स्वाकाररूपिणे मेधा दक्षिणामूर्तये नमः हारप्राय फणीन्द्राय सर्वविद्याप्रदायिने हाकाररूपिणे मेधा दक्षिणामूर्तये नमः हारप्राय फणीन्द्राय सर्वविद्याप्रदायिने हाकाररूपिणे मेधा दक्षिणामूर्तये नमः इति श्रीमेधा दक्षिणामूर्ति मन्त्रवर्णपदस्तुति सम्पूर्णम्। ओमित्येकाक्षरं ब्रह्म व्याहरन्ति त्रयः शिखाः तस्मै तारात्मने मेधा दक्षिणामूर्तये नमः नत्वायं मुनयः सर्वे परं याति दुरासदं नकाररूपिणे मेधा दक्षिणामूर्तये नमः मोहजालविनुन्मुक्तो ब्रह्मविद्याति यत्पदं मोकाररूपिणे मेधा दक्षिणामूर्तये नमः भवमाश्रित्ययं विद्वान् न भवो ह्यभवत्परः भकाररूपिणे मेधा दक्षिणामूर्तये नमः गगनाकारवद्भान्ता मनुभाचाखिलं जगत् गकाररूपिणे मेधा दक्षिणामूर्तये नमः वटमूलनिवासायो लोकानां प्रभुरव्ययः वकाररूपिणे मेधा दक्षिणामूर्तये नमः तेजोभिर्यस्य सूर्यो सौकालकृप्तिकरो भवेत् ते काररूपिणे मेधा दक्षिणामूर्तये नमः दक्षत्रिपुरसंहारे यकालविषभञ्जने दकाररूपिणे मेधा दक्षिणामूर्तये नमः
क्षिप्रं भवति वाक्सिद्ध्यर्यन्नामस्मरणानृणा शिकाररूपिणी मेधा दक्षिणामूर्तये नमः। नाकारवाच्यो यः सुप्तं संदीपयति मे मनः नाकाररूपिणी मेधा दक्षिणामूर्तये नमः। मूर्तयो ह्यस्तधायस्य जगज्जन्मादिकारणं मूकाररूपिणी मेधा दक्षिणामूर्तये नमः। तत्त्वं ब्रह्मासि परममिति यद्गुरो बोधितः सरे पतात्मने मेधा दक्षिणामूर्तये नमः। एमं विदित्वा ब्रह्माद्यादुषयो यान्ति निवृतिं एकाररूपिणे मेधा दक्षिणामूर्तये नमः। महतां देवमिच्छाकुर्निगमागमशिवोऽहं मकाररूपिणे मेधा दक्षिणामूर्तये नमः। महतां देवमिच्छाकुर्निगमागमयो शिवः मकाररूपिणे मेधा दक्षिणामूर्तये नमः। सर्वस्य जगतो ह्यन्तर्बहिर्यो व्याप्य संस्थितः यकाररूपिणे मेधा दक्षिणामूर्तये नमः। त्वमेव जगत्साक्षी सृष्टिस्थित्यन्तकारणम् मेकाररूपिणे मेधा दक्षिणामूर्तये नमः। धामेति धातृसृष्टेर्यत्कारणं कार्यमुच्यते धाङ्काररूपिणे मेधा दक्षिणामूर्तये नमः। प्रकृतेर्यत्परं जात्वा तादात्म्यं याति वै मुनिः प्राकाररूपिणे मेधा दक्षिणामूर्तये नमः। ज्ञानिनोऽयमुपाश्यन्ति तत्त्वातीतं चिदात्मकम् ज्ञकाररूपिणे मेधा दक्षिणामूर्तये नमः। प्रज्ञा सञ्जायते यस्य जाननामार्चनादिभिः प्रकाररूपिणे मेधा दक्षिणामूर्तये नमः। यस्य स्मरणमात्रेण नरो मुक्तसम्बन्धनात् यकाररूपिणे मेधा दक्षिणामूर्तये नमः। चेवेर्यन्नेन्द्रियाण्या पुर्विषयेष्विह जाड्यतं चकाररूपिणे मेधा दक्षिणामूर्तये नमः। चवर्यन्नेन्द्रियाण्या उर्विषयेष्वहि जाड्यतां चकाररूपिणे मेधा दक्षिणामूर्तये नमः। स्वान्ते विदां जडानां यो दूरे तिष्ठति चिन्मयः स्वाकाररूपिणे मेधा दक्षिणामूर्तये नमः। हारप्राय फणीन्द्राय सर्वविद्याप्रदायिने
ఆకార రూపిణి మీద దక్షిణామూర్తయే నమః. హారప్రాయ ఫణీంద్రాయ సర్వవిద్యాప్రదాయినే ఆకార రూపిణి మీద దక్షిణామూర్తయే నమః. ఇతి శ్రీ మేధా దక్షిణామూర్తి మంత్రవర్ణపదస్తుతి సంపూర్ణం.